ଜୟ ଜଗନ୍ନାଥ, ସମସ୍ତଙ୍କୁ ନମସ୍କାର। ଆଉ ଗୋଟେ ନୂଆ ଭିଡ଼ିଓକୁ ଆପଣମାନଙ୍କୁ ସ୍ୱାଗତ କରୁଛି। ତ ଆଜି ମୁଁ ମନ୍ଦିର ଆସିଛି। ଦେଖନ୍ତୁ, ଇଏ ହେଉଛନ୍ତି ଖରାଟିଆ ମହାଦେବ। ତ ଏଇଠି ଅଛନ୍ତି ପ୍ରଭୁ ଖରାଟିଆ ମହାଦେବ। ତ ବ୍ରାହ୍ମଣ ଆସିନାହାନ୍ତି, ପୂଜା ହେଇନି। ପୂଜା ହେଲେ ଆମେ ଅପେକ୍ଷା କରୁଛୁ। नित्यवृष्णाहं करिष्वणीश्वरि सर्वभूतानां स्वामिको हरिश्रीब्रह्मयो नमः। सुचाभ्याहमतिभ्यासं सुगोच्चाराय सुसेनं श्रमुखं कन्यहि तीर्थाय। ॐ तथा विष्णुं परमपदं सदा वसन्तसुरयङ्गिरिवजघ्रातं नमः दण्डुलाय नमः। ॐ श्रियासतं त्रिगुणः त्रिगुणात्मने त्रिमूर्ते नमः त्रिशाखां त्रिगुणां च बलपुत्राय नमः शिवार्पण। ॐ नागेन्द्र हराय त्रिलोचनाय भस्माङ्गनाय नमः शिवाय मदत्कण्ठे गराळनविराजितो सदाशिवतमन्दाकिनी बाबाग्नि गिरिजाननगदितदिसाकुलं सर्वं ब्रह्मयज् स्वर्णनिविस्वकरं मया शंकरः जम्बोवतदलबिन्दुवतजम्हालवतदालवस्त्रियस्ते लक्ष्मी संगवतिनाः होरात्रे पार्श्वे नक्षत्राणि रूपमस्नेहिन्नभ्यातो इष्टं सर्वलक्ष्मण पुष्पयो नमः। ॐ चाहारसमग्निः प्रधानदायिकाम इन्द्रियाय तामहं प्रतिगृह्णां जससाचवलेन च। ॐ वन्दे आद्य महादेव द्वितीय महेश तथा तृतीय डम्बरोधरं शङ्कर चतुर्थेनताः पञ्चमे पञ्चवक्त्रस्यं षष्ठे ईश्वर उच्यते सप्तमे धवळेश्वर अष्टमे कामनासनं नवमे वृषवाहनं दशमे पिनाकधरम् एकादशो भोलानाथं द्वादशः शिवमुच्यते तानि द्वादश नमामि त्रिसन्ध्याः पठेत् नरः। ॐ नमः शिवाय त्र्यम्बकाय वालुकेश्वराय गोकुमारे पुष्पयं समर्पयामि। आहारं जमदग्नि श्रद्धानदायिकामेन्द्रियाय तामहं प्रतिगृह्णामि दशसातबलेन सह पुष्पयं समर्पयामि। ॐ विषमवपुषहारं योगेन्द्र पूर्णचन्द्रहं दुःखिजन दुःखतातं पार्वती प्राणनाथ मदन दहन देव विषकण्ठ प्रणयति श्रीमती गोपाल सन्तोष चन्द्रमौलिः। ॐ त्रिशूलखड्गायं पुष्पय नमः। ॐ जवाकुसुमं ॐ दिव्यसङ्घं कृशानमो क्षीरोदात्मसम्भवं नमामि शशिनं भक्त्या शम्भोर्मुकुटमन्दनं धरणीगर्भसंवृतं दिव्यपुञ्ज समर्प्रभ कुमारशक्तिहस्तं च लोहितां नमाम्यहं प्रियङ्गुकुलिकश्यामां रूपेणां प्रतिमा बुद्ध समासम्यं गुणापेतं नमामि शशीनां सुतहम्। ॐ देवतानां ऋषीणां च गुरुकर्णकसन्निधो वन्दे भक्त्याः त्रिलोकेशाहं प्रणमामि। बृहस्पतिः ॐ हिमा कुन्दं मृणालभो सत्यानं परमगुरुं सर्वशास्त्रं प्रवक्तारं भार्गव प्रणमाम्यहम्। ॐ नीलाञ्जयनमचय प्रेक्ष्यो रविशून्यो महाग्रह छायाया गर्भसंवृतो वन्दे भक्त्या शनिश्चरम्। अर्धकाय महाघोरो चन्द्रादितो विमर्दकम् सिंहिकाया सुतमरुद्रः तं राहुप्रणमाम्यहम्। बलाळभ्रमसङ्कासः काराग्रह विमर्दकं रौद्ररौद्रात्मकं घोरं तं केतु प्रणमाम्यहम्। ॐ जत्रं सदाशिवतं महाग्नि वामन्निगृजाननपतिपदे साकुलं परमम्बरः मायाज्ज सर्वं विश्वमग्रं पायासुरसङ्गुरुः जम्बोवतः जम्बुवत जम्बालवत जालवहम्। ॐ नमः शिवाय त्र्यम्बकाय बालुकेश्वरहं देवताय तवाचरणारविन्दे भक्तिपुष्पायं समर्पयामि। ॐ नमः त्र्यम्बकाय महादेवाय परमेश्वराय परमाणि नैवेद्यं सुधां नमः। ॐ त्र्यम्बकाय विद्महे तत्पुरुषाय धीमहि तन्नं बालकेश्वराय प्रचोदयात्। प्राणाय स्वाहा प्राणाय स्वाहा व्यानाय स्वाहा उदानाय समानाय साम्रतिचन्दनाय जीवनात्मकाय वनस्पतेरपवित्रो गन्धाद्य स्मरणाग्रेण सर्वजीवानां समर्पयामि। चन्दनस्य महत्पूर्णं पवित्रपापनाशनापदं हरिनित्य लक्ष्मी वसति सर्वदा सुचक्षाः महद्भिभ्याः सुसंयं संकन्याभ्यां धियासि चन्दनम्। ସାଙ୍ଗମାନେ, ଆଜିର ଭିଡ଼ିଓଟି ମୁଁ ଏଇଠି ରଖୁଛି। ଯଦି ଆମ ଭିଡ଼ିଓଟି ଆପଣମାନଙ୍କୁ ଭଲ ଲାଗିଥିବ, ଭିଡ଼ିଓଟିକୁ ଲାଇକ୍ କରିବେ, ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରିବାକୁ ଜମାରୁ ବି ଭୁଲିବେନି। ଦେଖା ଆଉ ଗୋଟେ ଭିଡ଼ିଓରେ। ରହୁଛି, ନମସ୍କାର।